వృషాద్రిపతయే నమః. మేరుపుత్రగిరీశాయ సరస్వామితటీజుషే. ఓం నమో వెంకటేశాయ. అంజన పర్వతేశుడు, వృషాద్రిపతి, ఆనంద నిలయవాసుడు, స్వామి పుష్కరిణీ తీరమున విహరించేటటువంటి వాడు. శ్రీవైకుంఠ విరక్తాయ స్వామి పుష్కరిణీ తటే అని మంగళాశాసనము. అటువంటి శ్రీ వెంకటేశ్వర స్వామి దివ్య సన్నిధానంలో ఈరోజు ఋగ్వేద పారాయణం చేయడానికి ఉద్యుక్తులై ఉన్నాం. సమగ్రమైన ఈ ప్రపంచమంతా కూడా ధర్మంపై నిలబడి ఉంటుంది. ఎవరికి వారి తోచినట్లుగా ధర్మం అనబడదు. వేద ప్రణహితో ధర్మ, వేదముల ద్వారా చెప్పబడినదే ధర్మము. సత్యం వద, ధర్మంచర, మాతృదేవో భవ, పితృదేవో భవ, ఆచార్యదేవో భవ ఇత్యాది వాక్యముల చేత శృతి ధర్మమును మానవులకు బోధిస్తూ ఉన్నది. తల్లిదండ్రులను దైవముగా భావించమని, గురువులను అనుసరించి సద్బోధనలు పొందమని, పరులకు హింస చేయవద్దని చెబుతూ ఉన్నది. ధర్మాచరణ చేయమని, అధర్మ మార్గాన్ని విడిచిపెట్టమని మానవులకు వేదములు తెలుపుతూ ఉన్నాయి. ధర్మస్య విజయో అస్తు, అధర్మస్య నాశో అస్తు అని. ఈ విధంగా వేద విహితమైన ధర్మ మార్గాన్ని ఆచరించాలి. సాక్షాన్మూల ప్రమాణాయ విష్ణోరమిత తేజసే ఆద్యాయ సర్వవేదానాం ఋగ్వేదాయ నమో నమః. అన్యాపేక్షములైనటువంటిది, మూల ప్రమాణములైనటువంటి అమితమైన విష్ణువు యొక్క మహామహిమలను తెలిపేటటువంటి వేదములలో మొదటిదైనటువంటి ఋగ్వేదమూర్తికి నమస్కరిస్తూ, ఆ దేవదేవుని ఆశీస్సులతో శ్రీ వెంకటేశ్వర స్వామి దివ్య చరణాలను నమస్కరిస్తూ ఈనాటి వేదపారాయణాన్ని ప్రారంభిద్దాం. ఓం పశ్వానేతి దశచ్చస్య సూక్తస్య శాక్యః పరాశరోగ్నిః ద్విపదా విరాట్ పశ్వానతాయుంగుహాచదन्तన్నమో యుజానన్నమో వహంతం సజోషాధీరాః పదైరనుగ్మన్నుపత్వాసీదన్విశ్వే యజత్రాః రుద్రస్య దేవా అనువ్రతా గుర్భువత్పరిష్టిర్ద్యౌర్న భూమా వర్ధన్తీమాపః పన్వాసు శిష్విభృతస్య యో నాగర్భే సుజాతం పుష్టిర్న క్షితిర్న పృథ్వీ గిరిర్న భుజ్మక్షోదో న శంభూ అత్యో నాజ్మన్ సర్గః ప్రదక్తః సింధుర్నక్షోదః కఈం వనాతే జామిః సింధూనాం భ్రాతే వస్వస్రామిభ్యాన్న రాజావనాన్యత్తి యద్వాతాజూతో వనావ్యస్థా రగ్నిర్హాదాతి లోమా పృథివ్యాః శ్వసిత్యప్సు హంసో నసీదన్ కృత్వా చేతిష్ఠో విషామూషర్భుత్ సోమో న వేధాత ప్రాజాతః పశుర్న శిశ్వా విభుద్దూరే భాః రయిర్నేతి దశచ్చస్య సూక్తస్య శాక్యః పరాశరోగ్నిః ద్విపదా విరాట్ రయిర్న చిత్రాసూరో న సందృగాయుర్న ప్రాణో నిత్యో న సూనుః తక్వా న
भूर्निर्वनासि शक्तिपयो न धेनुः शुचिर्विभावा दाधारक्षेममोको न रण्वो यवो न पक्वो जेता जनानाम् ऋषिर्नस्तुभ्वा भिक्षुप्राशस्तो वाजीन प्रीतो वयो दधाति दुरोकाशोचिः क्रतुर्न नित्यो ध्याये वयो नावरम् विश्वस्मै चित्रो यदभ्राट् श्वेतो न भिक्षुरथो न रुक्मी त्वेषः समत्सु सेनेव सृष्टामन्दधात्यस्तुर्न दिद्युत्वेष प्रातीका यमोहा जातो यमो जनित्वञ्जारः कनीनाम् पतिर्जनीनाम् रम्वश्चराथा वयम् वा सत्यास्तन्नगावो नक्षन्त इद्धम् सिन्धुर्नक्षोदः प्रणीतीरैनोन्नवन्तगावस्वा अर्दृशीके वनेष्विति दशर्चस्य सूक्तस्य शाक्त्यः पराशरोऽग्निः द्विपदा विराट् वनेषु जायुर्मर्त्येषु मित्रो वृणीते सृष्टिम् राजे वाजुर्यम् क्षेमो न साधुः क्रतुर्न भद्रो भुवत्स्वाधीर्होता हव्यवाट् हस्ते तथा नो नृम्ना विश्वान्यमे देवान्धाद्गुहा निशीदन् इदन्तीमत्र नरो धियन्धा हृदायत्पष्टान्मन्त्राम् अशंसन् अजो रक्षाम् दाधारा पृथिवीम् तस्तम्भद्याम् मन्त्रेभिः सत्यैः प्रियापदानि पश्वो निपाहि विश्वायुरग्ने गुहागुहङ्गाः ययीञ्चिकेतगुहा भवन्तमायः ससादधारामृतस्य वीये श्रितम् गिरदासपन्त आदिद्वसूनि प्रवावाचास्मै वियो वीरुत्सुरोधन्महित्वोत प्रजा उत प्रसूष्वन्तः चित्तिरपान्दमे विश्वायुः सद्मे बधीराः सम्माया चक्रुः श्रीणन्निति दशर्चस्य सूक्तस्य शाक्यः पराशरोऽग्निः द्विपदा विराट् श्रीणन्नुपस्थाद्दिवम् भुरण्यस्थातुश्चरता मक्तोऽन्योर्नोत् पर्यदेशामेको विश्वेषाम् भुवद्देवो देवानाम् महित्वा आदित्ये विश्वे क्रतुञ्जुषन्त शुष्काद्यद्देव जीवो जनिष्ठाः भजन्त विश्वे देवत्वन्नामावृतम् सपन्तो अमृतमेवैः ऋतस्य प्रेषा ऋतस्याधीतिर्विश्वायुर्विश्वे अपांसि चक्रुः यस्तुभ्यम् दाशाद्यो वा ते शिक्षा तस्मै चिकित्वा रयिन्दायस्व होता निषत्तो मनोरपत्ये स चिन्मासाम्पतीरयीणाम् इच्छन्तरेतो मिथस्तनूषु सञ्जानतस्वैर्दक्षैरमूराः पितुर्न पुत्राः क्रतुञ्जुषन्तः श्रोषण्ये अस्य शासन्तुरासाः वीराय और्नोद्दुरः
पुरुक्षुः पिपेशनाकम् स्त्रुभिर्दमूराः शुक्र इति दशर्चस्य सूक्तस्य शाक्यः पराशरोऽग्निः द्विपदा विराट् शुक्रश्चो शुक्वाम् उषो न जारः पप्रासामीची दिवो न ज्योतिः परिप्रजातः कृत्वा बभूथ भुवो देवानाम् पिता पुत्रः सन् वेधा अदृप्तो अग्निर्वेदानन्दो धर्नगो नाम स्वात्मा पितॄणाम् जनेन सेवा आहुर्यः सन्मध्ये निषत्तो रण्वो दूरोणे पुत्रो न जातो रण्वो दूरोणे वाजी न प्रीतो विशोभितारीत् विशो यदह्वेदृभिः सनीला अग्निर्देवत्वा विश्वान्यस्याः न किष्टनेता व्रतामीनन्ति नृभ्यो यदेभ्यः सृष्टिम् च कर्ता तत्तु देदम् सो यदहन् समानैर्नृभिर्यद्युक्तो विवेदपांसि उषो न चारो विभावोऽस्रः संज्ञातरूपश्चिकेतदस्मै मनावहन्तो दुरोऽव्यृण्वन्नवन्त विश्वे स्वा अदृशीके वने मेत्येकादशच्चस्य सूक्तस्य शाक्यः पराशरोऽग्निः द्विपदा विराट् वने मा पूर्वी अर्यो मानीषा अग्निः सुशोको विश्वान्यस्याः आदैव्यानि व्रताचीकृत्वा नामानुषस्य जनस्य जन्म गर्भो यो अपाङ्गर्भो वनानाम् गर्भश्च स्थाताम् गर्भश्च रथाम् अद्रौचिदस्मा अन्तर्दूरोणे विशान्न विश्वो अमृतस्वाधीः स हि क्षपावाम् अग्निरायीणाम् दाशद्यो अस्मा अरम् सूक्तैः एताचीकित्वो भूमानि पाहि देवानाम् जन्ममर्तांश्च विद्वान् वर्धान्यम् पूर्वीः क्षपो विरूपास्थातुश्च रथामृतप्रावीतम् अराधिहोता स्वा अर्निषत्तः कृण्वन् विश्वान्यपांसि सत्या गोषु प्रशस्तिम् वनेषु दिशे भरन्त विश्वे बलिम् स्वर्णः विद्वानरः पुरुत्रासा पर्यन् पितुर्न जिह्वेर्विवेदो भरन्त साधुर्न वृद्धुरस्ते पशूरो यादेव भीमस्वेषः समत्सु उपप्रजिन्वन्निति दशर्चस्य सूक्तस्य शाक्यः पराशरोऽग्निः सृष्टुः उपप्रजिन्वन्नुषतीरुषन्तम् पतिन्न नित्यञ्जनायः सनीलाः स्वसारस्याभिमरुषीमजुष्रम् चित्रमुच्छन्ति मुषसन्नगावाः वीडुचिदृढापितरो न गुप्तैरद्रिम् वृजन्नङ्गीरसोरवेण चक्रदिवो बृहतो गातुमस्मे अहस्वर्विविदुः केतुमुस्राः दधन्धनयन्नस्य धीतिमादिधर्यो दीधिष्वो ओ विभृत्राः अदृश्यन्ति तपसो यन्त्यच्छा देवाञ्ज
जन्म प्रयासा वर्धयन्तीः मधीद्यतीम् बिभृतो मातरिष्वा गृहे गृहे श्वेतो जेन्योऽभूत् आदीम् राज्ञेन सहीयसे स चासन्नादूत्या अम्भृगावाणो विवाय महेयत्पित्र ईम्रसन् विवेकवत्सरत्पृषण्यश्चिकित्वान् सृजनस्तादृशतादिद्युमस्मै स्वायान् देवो दुहितरित्विषुन्धात् स्व आयस्तुभ्यन्तमा विभाति नमो आदाशादुषतो अनुद्योन् वर्धो अग्नेवयो अस्य द्विवर्हाया सद्राया सरथय्यञ्जुनासि अग्निम् विश्वा अभिवृक्षः सजन्ते समुद्रन्न स्रवतः सप्तयह्वीः न जामिभिर्विचिकिदेवयो नो विदा देवेषु प्रमादिम् चिकित्वा आयदिशे नृपतिन्ते ज आनक्षुचिरेतो निषिक्तम् द्यौरभीके अग्निः शर्धामनवद्यम् युवानम् स्वाध्यम् जनयत्सूदयच्च मनोनयोध्वानः सद्ययेत्येकः सत्रासूरो वस्वा ईशे राजानामित्रावरुणासु पाणिघोषप्रियममृतम् रक्षामाणा मानो अग्ने सख्या पित्र्याणि प्रवर्षिष्ठा अभिविदुष्कविः सन् नभो न रूपम् जारिमामीनाति पुरा तस्या अभिशस्ते रथीः निकाव्येति दशर्चस्य सूक्तस्य शाक्यः पराशरोऽग्निस्तृष्टुप् निकाव्या वेधशश्वातस्कर्हस्ते तथा नो नर्या पुरूणि अग्निर्भूवत्रयिपतीरयीणाम् सत्राचक्राणो अमृतानि विश्वा अस्मे वत्सम् परिषन्तन्न विन्दन्निच्छन्तो विश्वे अमृता अमूराः श्रमयुवः पदव्योऽधियन्धास्तस्थुः पदे पारमे चार्वग्नेः तिस्रो यदग्ने शरदस्वामिच्छुचिम् घृतेन शुचायः सपर्याय नामानि चित्तधिरे यज्ञियान्यसूदयन्त तन्वा असुजाताः आरोदासी बृहती वेवीदानाः प्ररुद्रिया जभ्रिरे यज्ञिया सह विदन्मर्तो नेमधीता चिकित्वानग्निम् पदे पारमेतस्थिवांसम् सञ्जानाना उपासीदन्नभिज्ञुपत्नीवन्तो नमस्यन् ऋक्वांसस्तन्वः कृण्वतः स्वाः सखा सख्यम् निमिषिरक्षामाणाः त्रिः सप्तयग्गुह्यानि त्वे इत्पदादीदन्निहिता यज्ञिया सह तेभिः रक्षन्ते अमृतम् सजोषाः पशूञ्च स्थातुश्च रथम् च वाहि विद्वान् अग्ने वयुनानि क्षितीनाम् यानुषक्षुरुधो जीवसेधाः अन्तर्विद्वान् अध्वानो देवयानानतन्द्रो दूतो आभवो हविर्वाट् स्वाध्यो दिवा सप्तयह्वीरायो दुरोऽभ्युदज्ञा आजानन्
विदद्गव्यम् सरमादृढमूर्वय्येनानुकम् मानुषी भोजाते विट् आये विश्वास्वपत्यानि तस्थः कृण्वानासो अमृतत्वाय गातुम् मह्ना महद्भिः पृथिवी वितस्थे माता पुत्रैरतितीर्थाय सेवेः अधिश्रियन्निदादुश्चारोमस्मिन् दिवो यदक्षी अमृता अगृण्वन् अधक्षरन्ति सिन्धावो न सृष्टा प्रणीचीरग्ने अरुषीरजानन् रयिर्नेति दशक्षस्य सूक्तस्य शात्यः पराशरोऽग्निस्तृष्टुप् रयिर्नयः पीतृभित्तो वा योधाः सुप्रणीतिश्चिकितुषो न शासुः शो न शीरतीथिर्न प्रीणानो होते वसद्मा विधतो वितारीत् देवो न यः साविता सत्यमन्मा क्रत्वा निपाति वृजनानि विश्वा पुरुप्रशस्तो अमतिर्न सत्य आत्मे वशेवोदिधिषाय्यो भूत् देवो न यः पृथिवीम् विश्वधाया उपक्षेति हितमित्रो न राजा पुरःसदः शर्मसदो न वीरा नवद्यापति जुष्टेव नारी तन्त्वानरोदम आनित्यामिद्धमग्ने सचन्दक्षितिषु ध्रुवासु अधिद्युम्नन्निदाधुर्भूर्यस्मिन् भवा विश्वायुद्धरुणो रयीणाम् विवृक्षो अग्ने मघवानो अश्युर्विसूरयो ददातो विश्वमायुः सनेमवायुम् समिधेश्वर्यो भागम् देवेषु श्रवासे दधानाः ऋतस्य हि धेनवो वावशानास्मदूद्धिः पीपयन्तद्युभक्ताः परावतः सुमतिम् भिक्षामाना विसिन्धावः समया सस्रुरद्रिम् द्वे अग्ने सुमतिम् भिक्षामाना दिविश्रवो दधिरे यज्ञियासः नक्ता च चक्रुरुषसा विरूपे कृष्णम् च वर्णामरुणम् च सन्धुः यान् राये मत्तान् सुषूतो अग्ने ते स्याममघवानो वयम् च छायेव विश्वम् भुवानंसि शक्ष्यावप्रिवान् रोदासी अन्तरिक्षम् अर्वद्भिरग्ने अर्वादोर्भिर्नृन् वीरैर्वीरान् वानुयामात्पोताः ईशानासः पितृवित्तस्य रायो विसूरयः शतहीमानो अश्युः एताते अग्न उचथानि वेधो जुष्टानि सन्तु मनासे हृदे च शकेमारायः सुधुरो यमन्ते धिश्रवो देवभक्तम् दधानाः उपप्रयन्त इति न वर्चस्य सूक्तस्य राहुगणो गोतमः अग्निर्गायत्री उपप्रयन्तो अध्वरम् मन्त्रम् घोषे माग्नये आरे अस्मे च शृण्वते यस्मीतीषु पूर्व्यः सञ्जग्मानासु कृष्टिषु अरक्षद्दासु शेकयम् उत ब्रुवन्तु जन्तव उदग्निर्वृत्रहाजानि धनञ्जयो रणे रणे यस्या दूतो अशिक्षये वेशी हव्यानि वीतये तस्मत्कृणोष्यद्भरम्
तमित्सु हव्यमङ्गिरस्सु देवं साहसो यहो जनाहुस्सु बर्हिषम् आचमहासिताम् इह देवान् उपप्रशस्तये हव्यासुश्चन्द्रवीतये न योरुपब्धिरश्म्यः शृण्वे रथस्य कश्चन यदग्नेयासीदूत्यम् त्वोतो वाज्यह्रायोभिपूर्वस्मादपारः प्रदाश्वाम् अग्ने अस्तात् उदर्जुमत्सु वीर्यम् बृहदग्ने विवाससि देवेभ्यो देवदाशुषे जुषस्वेति पञ्चर्षस्य सूक्तस्य राहुगणो गौतमः अग्निर्गायत्री जुषस्व सप्रथस्तमम् वचो देवप्सारस्तमम् हव्याजुह्वान आसनी अथादे अङ्गिरस्तमाग्ने वेधस्तमप्रियम् वोचेमब्रह्मा सानसि कस्ते जामिर्जनानामग्ने कोदाश्वद्भरः को हरस्मिन्नसि श्रितः पञ्जामिर्जनानामग्ने मित्रो असि प्रियः सखा सखिभ्य ईढ्याः यजानो मित्रावरुणा यजा देवाम् ऋतम् बृहत् आग्नेयक्षिस्वन्दमम् कात इति पञ्चर्षस्य सूक्तस्य राहुगणो गौतमः अग्निस्त्रिष्टुप् कात उपेतिर्मना सोमराय भुवादग्ने शन्तामाकामानीषा ओमा यज्ञैः परिदक्षन्त आपकेन वाते मनसा दाशेम एह्यज्ञ इह होतानि शीलादब्धः सुपूर एता भावानः अवातान् त्वारोदासी विश्वमिन्वेयजा महेशौ मनसाय देवान् प्रसु विश्वान् रक्षसो धक्ष्यज्ञे भवा यज्ञानामभिषस्तिपावा अथावाह सोमापतिम् हरिभ्यामादिथ्यमस्मै च कृमा सुदाव्ने प्रजावातावचा सावह्निरासा चाहुवेनि चासत्सीह देवैः वेशी होत्रमुदहोत्रय्या जत्र बोधिप्रायम् तर्जनितर्वसूनाम् यथा विप्रस्य मनुषो हविर्भिर्देवाम् अयाजः कविभिः कविः सन् एवाहोतः सत्यतरत्वमद्याग्ने मन्द्रया जुह्वा यजस्व कथादाशेमेति पञ्चर्षस्य सूक्तस्य राहुगणो गौतमः अग्निस्त्रिष्टुप् कथादाशेमाग्नयेकास्मै देवजुष्टोच्यते भामिनेगीः यो मत्येष्वमृता ऋता बाहोताय जिष्ठ इत्कृणोति देवाय यो अध्वरेषु शन्तामृता बाहोतातमो नमोऽभिराकृणध्वम् अग्निर्यद्वेर्मर्ताय देवान् स चाबोधातिमनासाय जाति स हि क्रतुः समर्यः स साधुर्मित्रो न भूतद्भूतस्य रथीः तम् मेधेषु प्रथमम् देवयन्तीर्विष उपब्रुवते तस्ममारीः स
नो नृणानृतामो रिषादा अग्निर्गिरो वासावेतु धीतिम् तनाच्छये मघवा नश्यविष्ठा वाजप्रसूता इषयन्तमन्मा एवाग्निर्गोता मेभिर्हृता भाविप्रेभिरस्तोष्टजातवेदाः स एषु द्युम्नम् पीवयत्स वाजम् स पुष्टियादिदोषमाचीकित्वान् अभित्वेति पञ्चर्चस्य सूक्तस्य राहुगणो गौतमः अग्निर्गायत्री अभित्वा गोतामा गिरा जाता वेदो विचर्षणे युम्नैरभिप्रणो नुमः तमुत्वा गोतामो गिरा रायस्कामोदुवस्यति युम्नैरभिप्रणो नुमः तमुत्वा वाजसाताममङ्गिरस्वद्धावामहे युम्नैरभिप्रणो नुमः तमुत्वा वृत्रहन्तामय्योदस्योन्द्रवधूनुषे युम्नैरभिप्रणो नुमः अवोचामरहूगणा अग्नये मधुमद्वचाः युम्नैरभिप्रणो नुमः हिरण्यकेश इति द्वादशर्चस्य सूक्तस्य राहुगणो गौतमः अग्निर्गायत्री आद्यास्तिस्रस्त्रिष्टुभः ततस्तिस्र उष्णिहः हिरण्यकेशो रजासो विसारे हिर्धुनिर्वाता इव ध्रजीमान् शुचिभ्राजा उषसो न वेदायशस्वतीरपस्युको न सत्याः आते सुपर्णा आमिनन्तम् एवैः कृष्णो नो नाववृषभो यजीदम् शिवाभिर्न स्मयामानाभिरागात् पतन्तिमिह स्तनयन्त्यभ्रा यदि मृतस्य पयासापि या नो नयन् मृतस्यापथिभिरजिष्ठैः अर्यमा मित्रो वरुणः परिज्वात्वचम् पृच्छन्त्युवारस्य योनौ अग्ने वाजस्य गोमात ईशानः सहसो यहो अस्मे धेहि जातवेदो महिश्रवाः स ईधानो वसुष्कविरग्निरीडेन्यो गिरा रेवस्मभ्यम् पूर्वणीकदीदिः क्षपोराजन्नुदत्मनाग्नेवस्तो ऋतोषसाः स दिग्मजम्भरक्षसोदः प्रदीप् अमानो अग्नभूतिभिर्गायत्रस्य प्रभर्मणि विश्वासुधीषु वन्द्या आनो अग्ने रयिम्भारसत्रासाहम्बरेण्यम् विश्वासु पृत्सु दुष्टरम् आनो अग्ने सुचेतुना रयिम् विश्वायुपोषसम् माभीकन्धेहि जीवसे प्रभूतास्तिग्मशोचिषे वाचो गोतमाग्नये भरस्वसुम् नयुर्गिराः यो नो अग्नेभिदा सत्यन्ति दूरे पादीष्टसः अस्माकमिद्वृधे भावा सहस्राक्षो विचर्षणिरग्निरक्षांसि सेधति होता गृणीत उक्थ्याः इत्थाहीति षोडशर्चस्य सूक्तस्य राहुगणो गौतम इन्द्रः अन्त्यायात
दध्यङ्मनुरथर्वाच पङ्क्तिः इत्था हि सोम इन्मदे ब्रह्मा चकारवर्धानम् शविष्ठवज्रिन्नोजसा पृथिव्या निःशासा अहिमर्चन्ननुस्वराज्यम् सत्त्वामददृशामदः सोमश्येनाभृतः सुतः येनावृत्रन्निरभ्यो जघन्था वज्रिन्नोजसार्चन्ननुस्वराज्यम् प्रेह्यभिः धृष्णुहि न ते वज्रो नियंसते इन्द्रानृण्णम् हि देशबोहनो वृत्रञ्जया अपोर्चन्ननुस्वराज्यम् निरिन्द्रभूम्या अधिवृत्रञ्जाघन्थनिर्दिवः सृजामरुत्वा तीरवाजीवधन्या इमापवोर्च्छन्ननुस्वराज्यम् इन्द्रो वृत्रस्य दोधातः सानुम् वज्रेण हीलितः अभिक्रम्यावाजिघ्नदेवः शर्माय चोदयन्नर्चन्ननुस्वराज्यम् अधिसानो निजिघ्नते वज्रेण शतपर्वणा मन्दार इन्द्रो अन्धासः सखिभ्यो गातुमिच्छत्यर्चन्ननुस्वराज्यम् इन्द्रतुभ्यमिदद्रिवोरुत्तम् वज्रिन्वीर्यम् यद्धत्यम् मायिनम् मृगन्तमुत्त्वम् माययावधीरच्छन्ननुस्वराज्यम् विदेवज्रासो अस्थिरम् नवतिर्नाव्या आनु महत्ता इन्द्रवीर्यम् बाह्वोस्ते बलम् हितमच्छन्ननुस्वराज्यम् सहस्रम् साकमच्चत परिष्टो भत विंशतिः शतैनमन्वानो न भुरिन्द्राय ब्रह्मोद्यातमच्छन्ननुस्वराज्यम् इन्द्रो वृत्रस्य तवीषीन्निराहन् सहसासहाः महत्तदस्य पौंस्यम् वृत्रञ्जाघन्वा आसृजदच्छन्ननुस्वराज्यम् इमे चित्तवा मन्यवेवेपे तेभियसामहि यदिन्द्रवज्रिन्नोजासा वृत्रम् मरुत्वा अवाधीरच्छन्ननुस्वराज्यम् न वेवासा न तन्यतेन्द्रम् वृत्रो विभीभयत् अभ्येनम् वज्रायसः सहस्राभृष्टिरायताच्छन्ननुस्वराज्यम् यद्वृत्रम् तव काशनिम् वज्रेण समयोधयः अहीमिन्द्रजिघांसतो दिविते भद्मधेशवोर्च्छन्ननुस्वराज्यम् अभीष्टनेते अद्रिवो यत्सा जगच्छरेजते त्वष्टा चित्तवा मन्यव इन्द्रावे विद्यते भियाच्छन्ननुस्वराज्यम् अहिनुयादा धीमसीन्द्रम् को वीर्या परः तस्मिन् दृम्णमुतक्रतुम् देवा ओजांसि सन्दाधुरच्छन्ननुस्वराज्यम् यामथर्वामनुष्पिता दध्यम् धियमत्रादा तस्मिन् ब्रह्माणि पूर्वथेन्द्र उक्था समग्मदाच्छन्ननुस्वराज्यम् इन्द्रो मदायेति न वर्चस्य सूक्तस्य राहु गणो गोतमः इन्द्रः पङ्क्तिः इन्द्रो मदाय वावृधेशवासे वृत्रः नृभिः तमिन्महत्स्वादिषूते मध्ये हवामहे सवाजे शुप्रणो विशत्
असि हि वीरसेन्योऽसि भूरि परादतिः असि दभ्रस्याचिद्वृधो यजमानाय शिक्षसि सुन्वते भूरि देवसु यदुदीरात आदयो भृष्टवे धीयते धना युक्ष्वामदच्युताहरीकम् हनः कम् वसौ दधोऽस्मान् इन्द्रवसौ दधः क्रत्वा महान् अनुष्वधम् भीम आवावृधे शवाः श्रियरुष्व उपाकयोर्निशिप्रीहरीवान् दधे हस्तायोर्वज्रामायसम् आपप्रोपार्थीवम् रजो मद्वधेरोचनादिवि नत्वा इन्द्र कश्चन न जातो न जानिष्यतेति विश्वम् ववक्षिथा यो अर्यो भक्तभोजानम् पराददादिदाशुषे इन्द्रो अस्मभ्यम् शिक्षतु विभाजा भूरि देवसु भक्षीयत वराधासः मदे मदेहि नो ददिर्यूथागवा मृजुक्रतुः सङ्गृहाय पुरुषतो भाया हस्त्यावसु शिशिहिराय आभारा मादयस्व सुते स चाशवासे शूरराधासे विद्माहित्वा पुरोवसुमुपकामान् ससृज्महेथा नो विता भावा एते ता इन्द्रजन्तवो विश्वम् पुष्यन्ति वार्यम् अन्तर्हिख्यो जनानामर्यो वेदो अदाशुषान्तेषान्नो वेद आभारा उपोष्विति षडर्चस्य सूक्तस्य राहुगणो गोतमः इन्द्रः पङ्क्तिः अन्त्या जगति उपोशुश्रोणिः गिरो मघावन्माता इव यदा नः सोमृतावतः कर आदत्थया स इद्यो जान्मिन्द्रते हरि अक्षन्नमी मदन्तह्यवप्रिया धूषता अस्तोषतस्वभानवो विप्राणविष्ठया मतीयो जान्विन्द्रते हरि सुसन्दृशन् वयम् मघावन्वन्दिषीमहि प्रणूनम् पूर्णवन्धुरस्तुतो याहि वशान् अनुयो जान्विन्द्रते हरि सघातम् वृषाणम् रथमधीतिष्ठादि गोविदम् यः पात्रम् हारियोजनम् पूर्णमिन्द्रचिकेतदियो जान्विन्द्रते हरि युक्तस्ते अस्तु दक्षिण उत सव्यः शातक्रतो तेन जायामुपप्रियाम् मन्दानो याह्यन्दासो यो जान्विन्द्रते हरि युरश्मीते ब्रह्मणा केशिना हरि उपप्रयाहि दधिषेकभस्त्योः उत्वा सुतासो रभसा आमन्दिषुः पूषन्वान् वज्रिन् समुपत्न्यामदः शान्ता पृथिवी शिवमन्तरिक्षम् द्यौर्नो देव्यभायन्नो अस्तु शिवादिशः प्रदिशा उद्दिशो न आपो विश्वतः परिपान्तु सर्वतः शान्तिः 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 श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ओम्।